इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका मुदिता वेतालः। आदौ मुख्यवार्ताः। केन्द्रीय मंत्री नितिन गडकरी प्रोक्तवान् यत् प्रशासनम् आगामिनं वर्षद्वयं यावत् देशस्य राजमार्गाणां स्थितिं सुदृढयितुं 10 लाख कोटि रूप्यकाणां निवेशार्थं योजनां निर्माति। प्रधानमन्त्री श्री नरेन्द्र मोदी श्वः अम्बेडकर जयन्त्यवसरे हरियाणा राज्ये अनेकासां परियोजनानां शुभारम्भं करिष्यति। केन्द्रं पश्चिम बंगालस्य मुर्शिदाबाद जनपदे जातां हिंसां निध्याय स्थितिम् अवलोकयति। तत्र स्थितिः चिन्तापूर्णा अस्ति, परं नियन्त्रणे वर्तते। सम्पूर्णे अपि भारते पारम्परिक सत्स्योत्सवः हर्षोल्लासेन आचर्यमाणः अस्ति। अपि च राजस्व गुप्तचर निदेशालयेन मिजोरमस्य बहिस्थलस्य समीपे मैथम्फेटामाइन इति 250 कोटितोप्यधिक मूल्यात्मकस्य मादक पदार्थाः निगडिताः। अथ वार्ताः विस्तरेण। प्रशासनम् आगामिनं वर्षद्वयं यावत् देशस्य राजमार्गाणां स्थितिं सुदृढयितुं 10 लाख कोटि रूप्यकाणां निवेशार्थं योजनां निर्माति। अत्र पूर्वोत्तर क्षेत्रेषु अथ सीमवर्ती क्षेत्रेषु विशेषतया ध्यानं प्रदास्यते। एकेन वार्ताभिकरणेन समं प्रकाशिते साक्षात्कारे पथ परिवहन राजमार्ग मन्त्री नितिन गडकरी इत्येषः उक्तवान् यत् केन्द्रम् आगामिने वर्षद्वये देशस्य आधारभूत संरचनासु परिवर्तनाय कार्यं करोति, येन अस्माकं देशस्य राजमार्गाः संयुक्त राज्य अमेरिका देशस्य मार्गसमानाः भवेयुः। श्री गडकरी कथितवान् यत् पूर्वोत्तर क्षेत्रेषु त्वरित प्रभावेण मार्गाणां दृढीकरणस्य आवश्यकता अस्ति, यतोहि पूर्वोत्तरस्य क्षेत्राणि समस्यायुतानि सन्ति, अथ अनेकेषां देशानां सीमाः एतैः सह संयुक्ताः भवन्ति। पथ परिवहन मन्त्री कथितवान् यत् पूर्वोत्तर राज्येषु 84,700 राजमार्ग परियोजनानां निर्माणं भविष्यति, या हि खलु भूयोऽपि 321,000 किलोमीटर मिताः सुदीर्घाः भविष्यन्ति। श्री गडकरी एतदपि सूचितवान् यत् नागपुरे महत्वपूर्णाः तीव्र परिवहन परियोजनाः प्रचाल्यमानाः सन्ति। एतासु 35,100 आसन समन्वितानि प्रदूषण रहितोर्जा स्रोतोभिः सञ्चाल्यमानानि बसयानानि सम्मिलितानि सन्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी श्वः अम्बेडकर जयन्त्युत्सरे हरियाणा राज्ये अनेकासां परियोजनानां शुभारम्भं करिष्यति। तावत् प्रधानमन्त्री हिसार स्थलात् अयोध्या नगराय वाणिज्यिक उड्डयनार्थं हरित ध्वजं प्रदर्शयिष्यति। सममेव असौ हिसार विमानपत्तन स्थले नवस्थलीय भवनस्य निर्माणाय आधारशिलाम् अपि स्थापयिष्यति। तत्रैव यमुना नगरे प्रधानमन्त्री दीनबन्धु छोटूराम थर्मल पावर प्लांट इत्येतस्य संयन्त्रस्य विद्युत एकांशस्य भारतमाला परियोजनायाः अन्तर्गत 14 किलोमीटर मितात् अपि अधिक सुदीर्घां रेवाड़ी मार्ग परियोजनां समेत्य भूयोऽपि 1,000 कोटि मुद्रायाः विकास परियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति। भारतीय संविधानस्य निर्माता बाबा साहेब डॉक्टर भीमराव अम्बेडकर वर्यस्य 35,100तमीं जयन्तीम् उपलक्ष्य श्वः नवदिल्ल्यां संसद भवनस्य प्राङ्गणे स्थिते प्रेरणास्थले एकः समारोहः आयोजयिष्यते।
कार्यक्रमस्य समारम्भे राष्ट्रपति पदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखड़ वर्यः, प्रधानमन्त्री श्रीनरेन्द्र मोदी, लोकसभायाः अध्यक्ष ओम बिरलाः, केन्द्रीयमन्त्रिणः, सांसदाः अथ अन्ये प्रतिष्ठिताः गणमान्याः बाबा साहेब भीमराव अम्बेडकर वर्यस्य प्रतिमायां पुष्पाञ्जलिम् अर्पयिष्यन्ति। श्रद्धाञ्जलि समर्पणानन्तरम् एषः कार्यक्रमः मध्याह्नं 12:00 यावत् सामान्य जनेभ्यः उद्घाटितः भविष्यति। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एयर चल दूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय युव प्रकरण क्रीडा मंत्री डॉक्टर मनसुख मंडाविया इत्यमुना विकसित भारतस्य निर्माणाय डॉक्टर भीमराव अम्बेडकर वर्यस्य समानतायाः, न्यायस्य, भ्रातृत्वस्य च दृष्टिकोणेभ्यः प्रेरणाम् आदाय यूनाम् आह्वानं कृतम्। डॉक्टर मंडाविया मन्त्रालयेन आयोजितस्य जय भीम यात्रां हरितध्वज प्रदर्शनात् पूर्वं पटनानगरस्य ऐतिहासिके गान्धी उद्याने मम भारतस्य यूनः स्वयंसेवकान् च सम्बोधयन् आसीत्। सः अवदत् यत् देशस्य युवानः भारतीय संविधानस्य भावनाम् आदरं कुर्वन्तु, तेषां पालनं च अवश्यमेव कुर्वन्तु इति। डॉक्टर मंडाविया इत्यनेन प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रदत्तस्य 5 प्राणानाम् अनुसरणाय यूनाम् आग्रहः कृतः। मोदी जी केवल संकल्प व्यक्त नहीं करते हैं, लेकिन जो संकल्प करते हैं इस संकल्प को सिद्धि की ओर ले जाने के लिए रास्ता भी बताते हैं, और यही रास्ता है हमारा 5 प्राण। मोदी जी ने देश के नागरिकों को 5 प्राण दिलवाते हुए कहा कि जब देश आजादी का शताब्दी वर्ष मनाता हो, यानी कि देश की आजादी का 100 वर्ष पूर्ण हुआ हो, तब हमें विकसित बनना है। पदयात्रा प्रतिष्ठित गान्धी उद्यानात् आरभ्य पटना नगरस्य विभिन्नेषु भागेषु सम्भूय उच्च न्यायालयस्य समीपं डॉक्टर अम्बेडकरस्य प्रतिमायाः पार्श्वे पूर्णा जाता। दिल्ली सर्वकारेण अद्य राष्ट्रिय राजधान्यां डॉक्टर भीमराव अम्बेडकर जयन्ती दिवसस्य निमित्तं पदयात्रायाः आयोजनं कृतम्। मुख्यमंत्री रेखा गुप्ता पदयात्रां हरितध्वजं प्रदर्शितवती, यस्यां सहस्रं यावत् बालकाः भागं गृहीतवन्तः। आयोजने सा प्रोक्तवती यत् दिल्ली सर्वकारः डॉक्टर अम्बेडकर वर्येण प्रदर्शित मार्गम् अनुसर्तुं समर्पितः अस्ति। हम बाबा साहब के चरणों में कोटि कोटि नमन करते हैं, जो भारत के भाग्य विधाता हैं, और उन्होंने जो भारत के प्रत्येक वासी के लिए किया वो जीवन में ना कोई कर सकता है, और आगे तक की पीढ़ियां उन्हें स्मरण करें। दिल्ली सरकार के प्रत्येक स्कूल में बच्चों को उनके जीवन के अध्ययन का पूरा लाभ मिले, इसकी हम इस बार योजना हमने बनाई है, और बाबा साहब का जीवन चरित्र बच्चों को दिखाया जाए, सुनाया जाए, इसकी व्यवस्थाएं की है। सम्पूर्णे अपि भारते पारम्परिक सत्स्योत्सव हर्षोल्लासेन आचर्यमाणः अस्ति। तावत् पञ्जाब प्रान्ते बैसाखी, केरल राज्ये विशुः, पश्चिम बंगाले पोइला, बोईशाखः, असम राज्ये बोहागः उत बिहु इत्येषः, अथ तमिलनाडु राज्ये पुथाण्डु इत्येषः महता उल्लासेन परिपाल्यन्ते। अवधेयं यत् बैसाखी इति पर्व गुरु गोविन्द सिंह द्वारा खालसा पंथस्य स्थापनायाः प्रतीक पर्वत्वेन अपि परिपाल्यते। दिनमिदम् उपलक्ष्य राष्ट्रपति पदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखड़ वर्यः, प्रधानमन्त्री नरेन्द्र मोदी च देशवासिभ्यः शुभकामनाः प्रदत्तवन्तः। अथ जलियावाला बाग प्रकरणे वीरतां गतेभ्यः श्रद्धाञ्जलिम् अपि अर्पितवन्तः इति वार्ताः।